गणानाम् क्त्वा गणपतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये नमः गणाम् त्वा गणपतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये नमः महा पतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये न महा ॐ गणपतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये नमः पतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये नमः महा। ॐ गणना गणपतिगुम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये गणपतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये न महा ॐ गणा गणपतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृणोतिभिः सीदसादनम् महागणपतये नमः महा ओ। पतिगुम्भवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आनशृण्वन्ोतिभिः सीदसादनम् महागणपतये नमः